ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात्स्तुतैरमैर्गणैर्व्याघ्रकृत्यं वसानं विश्वानं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर। ओं गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम याहं जानि गर्भधमात्वं जासि गर्भध्वमं गायत्री त्रिष्टुप् जगत्तनुष्टुप् पङ्क्त्या सह वृत्तुस्नेहा तत्पुषुचभे सम्यन्तु त्वा द्विपदायास्त्रिपदा त्रिपदायाश्च खट्पदा विछन्दायाश्च छन्दासूचभे सम्यन्तु त्वा सहस्तोमास छन्दसंज्ञावृतः सप्रमहर्ष्यः सप्तदव्याः पूर्वेकां पन्था अनुदृश्य धीरा अन्बाले विदध्यो नरस्मिन् ॐ यजाग्रतो दूरमुदयति दैवं तदुसुप्तस्य तथैवेति दूरङ्गमं ज्योतिकां ज्योतिरेक तन्मे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशो मनीखिनं यज्ञे किरवन्तु विदधे सुधीराय यत्पूर्वे यच्छमन्ता प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानौत चेतो धृतिश्च ज्योतिरन्तर्गतं प्रजासु अस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। ओम येनेदं भूतं भून भविष्यत्परे परिघृतं तेन सर्वं येन यज्ञस्तायते सप्तहोतात तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचसामजुङ्गुं यस्मिन् पपिष्ठतारणाधिवारा यस्मिन् चितङ्गुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ सुगादस्मानिघ्नमनुष्यानेन यतः श्रीवाजिन इव कृतप्रतिष्ठं यज्जीरञ्जभिष्ठ तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओं सहस्रदीर्घा वरुकसहस्राक्ष सहस्रपात सभूमिं सर्वतः स्थित्वा अत्यतिष्ठ दशाङ्गुलं पुरुखं ये वेदङ्गों सर्वं यदुदभूतं याति च भाव्यम् उतामृतत्तु सैषामयदनेनातिरोहति एतावानस्य महिमा तुज्यायां वपुरुषः पादवस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्ध्वम् उदयतपुरुषः पादवस्य या भवता पुनः ततो विश्वं व्यक्रा